श्रीगुरुभ्यो नमः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। हिंदू धर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम, विश्वं शांति समन्वितम्। एवम् इदानीम् अस्माकं वर्गः तत्र कारके पंचमी विभक्तेः विवरणं चलति। तत्रापि अहम् उक्तवान् गतसप्ताहे तत्र कारकपञ्चमी, उपपदपञ्चमी, तदनन्तरं कर्मप्रवचनीय पंचमी इति पंचमी विभक्ति विधायक विषयाः त्रयः। तत्र कारकपञ्चमी इत्यत्र मुख्यतः ध्रुवमपाये अपादानम् इति अपादानसंज्ञानन्तरम् अपादाने पञ्चमी इति तत्र मुख्यं सूत्रम् अस्माभिः दृष्टम्। अपादाने पञ्चमी इति कारकविभक्तिविधायकं सूत्रम्। तत्र तत्सूत्रं तु अपादाने पञ्चमी इति कारकपञ्चमी विधायकं सूत्रं मुख्यतः एकं। तदनन्तरं विशेषसन्दर्भेषु पंचमी विभक्ति अपादानकारक विधायकानि सूत्राणि अन्यानि अपि सन्ति। परन्तु तत्र अपादाने पञ्चमी इति पंचमी विभक्ति विधायक सूत्रं तत्र एकमेव। अपादानकारक विधायकानि सूत्राणि अनेकानि सन्ति। अपादानकारक विधायकानि सूत्राणि अनेकानि सन्ति, परन्तु विभक्ति विधायकं सूत्रं कारक विभक्ति विधायकं सूत्रम् एकमेव अपादाने पञ्चमी इति। उपपद विभक्ति विधायकानि सूत्राणि अन्यानि, तेषां विषये अस्माकं प्रतिपादनं भवेत्। तत्र वयं वृक्षात् पर्णं पतति इत्यादि उदाहरणं दृष्टवन्तः। तत्र एतदपि चर्चितवन्तः, पुनस्मारणाय वदामि। वृक्षात् पर्णं पतति इत्यत्र विश्लेषः जायते, तर्हि वृक्षात् पर्णस्यापि विश्लेषः अस्ति, अनन्तरं पर्णस्य वृक्षादपि विश्लेषः अस्ति। तर्हि किमर्थं वृक्षस्यैव सम्प्रदान अपादानसंज्ञा भवति, पर्णस्य नास्ति इति विषयेपि वयं तत्र उक्तवन्तः। तत्र वृक्षस्य कर्तृसंज्ञापि वृक्षस्य तत्र कर्तृसंज्ञापि भवति, अनन्तरं तत्र अपादानसंज्ञापि भवति। तर्हि वृक्षस्य कर्तृसंज्ञापि भवति, अपादानसंज्ञापि भवति। तयोर्मध्ये विप्रतिषेधे परं कार्यम् इति एकस्य एका एव संज्ञा भवति तत्र इति नियमः। तत्र आगडारात् एका संज्ञा, एकस्य एका एव संज्ञा भवति। तर्हि तत्तु पञ्चमी भवति, अन्यथा अपादानसंज्ञा भवति, अन्यथा तत्र कर्तृसंज्ञा भवति। तर्हि तत्र विप्रतिषेधबलेन तत्र अपादानसंज्ञा भवति इति तस्मात् उक्तम् अस्ति। तत्र तस्य चर्चा जाता। तदनन्तरं पुनः तत्र वयं तत्र जुगुप्सा विराम प्रमादार्थानाम् उपसंख्यानम् इति एकं वार्तिकमपि वयं तत्र दृष्टवन्तः। तदनुसारं पापात् जुगुप्सते, अधर्मात् विरमति, अनन्तरं धर्मात् प्रमाद्यति इत्यादि उदाहरणानि अपि दृष्टवन्तः। तदुत्तरं तत्र चोरात् बिभेति इत्यादि उदाहरणानि दृष्टवन्तः। चोरात् बिभेति, व्याघ्रात् रक्षति इति उदाहरणद्वयं तत्र दृष्टम् अस्माभिः। भीत्रार्थानां भयहेतुः इति विषयः आसीत् तत्र चर्चायाः। भीत्रार्थानां भयहेतुः इति सूत्रानुसारं तत्र भयार्थानां त्राणार्थानां च प्रयोगे भयहेतुः अपादानं स्यात् इति तत्र उक्तम्। तदनुसारं चोरात् बिभेति, व्याघ्रात् रक्षति इति एतावत्पर्यन्तं वयं गतसप्ताहे दृष्टवन्तः। तत्र शिष्यः उपाध्यायात् अधीते इति एकः विषयः विचर्चितः अस्माभिः।
उपाध्यायादधीते इत्यत्र आख्यातोपयोगे इति तत्र सूत्रं वयं दृष्टवन्तः। आख्यातोपयोगे इति नियत तत्र किमस्ति नियमपूर्वकविद्यास्वीकारे नियमपूर्वकविद्यास्वीकारे इतः अस्माकम् अद्यतनविषयः। नियमपूर्वकविद्यास्वीकारे किं भवति इत्युक्तं तत्र यस्मादधीते तस्य अपादानसंज्ञा भवति। अर्थात् नियमपूर्वकविद्या स्वीकारे वक्ता अपादानं स्यात् इति। यत्र नियमपूर्वकविद्या स्वीकारः भवति तत्र वक्ता अपादानं स्यात्। तस्मात् पञ्चमी विभक्ति भवति। शिष्यः उपाध्यायात् अधीते इति उदाहरणम् उक्तम्। तत्र शिष्यः उपाध्यायः तत्र वक्ता। वक्ता इत्युक्ते अध्यापयिता इत्यर्थः। अत्र वक्ता इत्युक्ते नियमपूर्वकविद्यास्वीकारे वक्ता अपादानं स्यात्। वक्ता इत्युक्ते अध्यापयिता। यः अध्यापनं करोति सः अस्ति। तस्मात् नियमपूर्वकविद्यास्वीकारः भवति। तत् किमर्थम् इत्युक्ते वयं बहून् विषयान् जानीमः, कुतश्चित् शृणुमः। यदा उदाहरणाय बहवः बहूनि चलनचित्रगीतानि अपि जानन्ति। तत्सर्वं किं नास्ति, तत्सर्वं नियमपूर्वकविद्यास्वीकारः इत्यत्र न अन्तर्भवति। यदा यदा नटस्य गाथां शृणोति इति सिद्धान्तकौमुद्याम् उदाहरणमस्ति। नटस्य गाथां शृणोति। नटस्य गाथां शृणोति इत्यस्य किमस्ति, तत्र कश्चन नटः सः किमपि तत्र गाथां श्रावयति, गीतं श्रावयति, तत्र इतिहासं किमपि श्रावयति। गाथा इत्युच्यते कविताः भवन्ति। कदाचित् वयं तत् पठामः च, तस्य पुनः रिपिटेशन् अपि कुर्मः। यदा चलनचित्रादिकं दृष्ट्वा चलनचित्रस्य गीतानि अपि वयं स्मरामः, तद् वदामः च। परन्तु तत्र किं नास्ति, तत्र नियमपूर्वकविद्यास्वीकारः इति विषयः नास्ति। नियमपूर्वकविद्यास्वीकारः इति विषयः नास्ति इति कृत्वा तत्र नटः किमपि डयलाग् वदति, तद् डयलाग् पुनः बहवः तद् अनुकुर्वन्ति च, परन्तु सः नटः अध्यापयिता नास्ति, वक्ता नास्ति। कश्चन शोले इति सिनेमां दृष्टवान्, तत्र अम्जद् खान् किमपि वदति, तत् श्रुत्वा तद् बालकाः अपि तदेव तस्य उच्चारणं कुर्वन्ति। तर्हि सः वक्ता भवति वा? अम्जद् खान् न भवति। सः न अध्यापयिता भवति, सः नटः। नटस्य गाथां शृणोति इति प्रयोगः तेन भवति। अर्थात् तत्र किं नास्ति, तत्र एतत् नास्ति, तत्र नियमपूर्वकविद्यास्वीकारः नास्ति। विद्यास्वीकारः भवति, परन्तु नियमपूर्वकत्वं नास्ति। किमपि किमपि वदति, किमपि किमपि जानीयात्, सः भिन्नः विषयः, परन्तु तत्र मुख्यतः नियमपूर्वकत्वं नास्ति इति कृत्वा तस्मादेव अत्र सूत्रे उक्तम् आख्यातोपयोगे इति। तत्र आख्यातोपयोगे इत्यनेन तत्र किम् अवगन्तव्यं, यत्र नियमपूर्वकविद्यास्वीकारः भवति तत्रैव किं भवति, एकक्षणम्। तर्हि तत्र एवमस्ति, नियमपूर्वकविद्यायाः स्वीकर्ता शिष्यः इति अस्ति। नियमपूर्वकविद्यायाः स्वीकर्ता शिष्यः, अनन्तरं तत्र पुनः किं भवति, उपाध्यायात् अधीते शिष्यः इत्यस्य वदति। अतः शिष्यः कर्ता, तस्य अध्यापयिता उपाध्यायः। अतः उपाध्यायः अपादानम्, उपाध्यायात् पञ्चमी, अपादाने पञ्चमी इति तत्र सूत्रम्। अपादाने पञ्चमी इति सूत्रम् इति एतद् उदाहरणम् अस्माभिः ज्ञातव्यं। शिष्यः उपाध्यायात् अधीते इति अस्ति एकं। तर्हि अत्र एतस्य विवरणं तु तत्र दत्तं मया तद्दिने। किमस्ति तत्र सूत्रमस्ति,
आख्यातोपयोगे इति सूत्रमस्ति। आख्यातोपयोगे एतत् पञ्चमी विभक्तेः एकं मुख्यं सूत्रमस्ति आख्यातोपयोगे इति। भवन्तः अत्र द्रष्टुं शक्नुवन्ति। इदं सूत्रमस्ति आख्यातोपयोगे इति। तत्र पश्यतु, तत्र उक्तवान् नटस्य शृणोति इति उक्तवान् अहं। नटस्य शृणोति, नटस्य गाथां शृणोति इति अस्ति। नटस्य शृणोति इत्यस्य आशयः एवमस्ति। अर्थात् तत्र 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 किं भवति, तत्र नियमपूर्वकविद्यास्वीकारः नास्ति इति तस्य आशयः। एतद् आख्यातोपयोगे इति। इदं सूत्रं तस्य प्रमाणमस्ति। तदनन्तरं वयम् अग्रे गच्छामः। तत्र अग्रे अस्ति, अग्रिमम् एकम् उदाहरणमस्ति, तत् पश्यामः वयं। तन्तुभ्यः पटः भवति इति अपरम् एकः विषयः। तन्तुभ्यः पटः भवति इति एकं वाक्यं। तत्र तन्तुभ्यः इति पञ्चमी विभक्ति। तत्र नियमः अस्ति, यदा तन्तुभ्यः पटः उत्पन्नः भवति, अर्थात् तत्र तस्य किं वदामि, तत्र जायमानः अस्ति, पटः अस्ति, पटः जायमानः अस्ति। जायमानस्य पटस्य हेतुः तन्तुः भवति। तस्मात् तत्र किं भवति, तस्मात् अपादानसंज्ञा भवति। तस्य एकः नियमः अस्ति। किमस्ति तत्र नियमः इत्युक्ते जनिकर्तुः प्रकृतिः इति कश्चन नियमः। जनिकर्तुः प्रकृतिः। महोदय, मम एकः प्रश्नः अस्ति। तत्र सप्तमी भवितुम् अर्हति किल? कुत्र? कौसल्यायां रामः जनितः इति, परन्तु तत्र भावः भिन्नः अस्ति खलु। कौसल्यायां रामः जातः इति भिन्नः भावः। अत्र भावः भिन्नः। विवक्षातः कारकाणि भवन्ति इति सर्वदा अहं वदामि। कस्यचित् विवक्षानुसारम् अत्र अस्ति। अत्र विवक्षा एवमस्ति। यदि कौसल्यायां जातः इत्यत्र विवक्षा भिन्ना अस्ति, तत्र वक्तुः इच्छा भिन्ना अस्ति, तत्र अधिकरणत्वं सः दर्शयितुम् इच्छति, सः भिन्नः विषयः। कारकाणां प्रयोगे विकल्पाः भवन्ति एव। किमर्थं? कारकाणि विवक्षातः भवन्ति इति नियमः। अर्थात् यस्य वक्तुः, यदि भवान् तथा वक्तुम् इच्छति, भवान् वक्तुं शक्नोति, तत्र दोषः नास्ति, तथा दोषः नास्ति। परन्तु सामान्यनियमाः प्रतिपाद्यन्ते। परन्तु कुत्रचित् एवम् अस्ति, विवक्षानुसारं तत्र यदा तद् भवन्तः इदानीम् अग्रे वयं पश्यामः। षष्ठी विभक्ति यदा वयम् आरम्भं कुर्मः, तदा वयन्तः इतोपि अधिकं ज्ञातुं शक्नुवन्ति। तत्र यदा वयं पूर्वमपि दृष्टवन्तः, अकथितं च इति सूत्रं पठितवन्तः। अकथितं च इति सूत्रे अपि वयम् एतदेव दृष्टवन्तः, संज्ञायाः अविवक्षायाम् इति अस्ति। तत्र विवक्षा नास्ति। तर्हि विवक्षा कथं भवति? विवक्षा तु वक्तुः इच्छा अस्ति। वक्ता यदा इच्छति तदा अस्ति। यदा वयं बलिं याचते वसुधाम् इत्यपि वक्तुं शक्यते, बलेः वसुधां याचते इत्यपि वक्तुं शक्यते, तत्र दोषः नास्ति। तत्र एव तृतीया एव, तत्र बलिं याचते वसुधाम् इत्येव वक्तव्यम् इति नियमः नास्ति। परन्तु यदि अविवक्षा अस्ति, एवमपि प्रयोगः भवति इति कथनस्य आशयः। स्पष्टं जातम् इति मन्ये। आम् महोदय। एवं तर्हि प्रयोगः अस्ति एव, प्रयोगः नास्ति इति न। तन्तुभ्यः पटः भवति इति अस्ति। तर्हि अत्र जनिकर्तुः प्रकृतिः इति सूत्रमस्ति। जनिकर्तुः प्रकृतिः इत्युक्ते कः अर्थः? जायमानस्य हेतुः। जनिकर्तुः यस्य जन्म भवति, जनिकर्ता इत्युच्यते। उदाहरणाय अत्र पटः भवति इति अस्ति। अत्र जायमानः किमस्ति? अत्र जायमानः पटः अस्ति। अत्र जायमानः पटः अस्ति। तस्मात् जनिकर्ता कः अस्ति? पटः अस्ति। कारण पटः भवति खलु, पटः भवति, जनिकर्ता पटः भवति। तस्मात् जनिकर्ता पटः भवति इति कृत्वा तत्र किं भवति? तस्मात् यदा जायमानस्य इति अस्ति, जनिकर्तुः इति शब्दस्य विवरणमस्ति जायमानस्य इति। जनिकर्तुः जनेः कर्ता, जनेः कर्ता इति जनिकर्ता, जनेः कर्ता इति जनिकर्ता, तस्य जनिकर्तुः इति अस्ति। तस्य अर्थः अस्ति जायमानस्य।
हेतुः प्रकृतिः। प्रकृतिः इत्यस्य विवरणमस्ति हेतुः। कस्मात् जायते, कस्मात् जायते इति विषयः। जनिकर्तुः कश्चन हेतुः भवति, तस्मादेव प्रभवति, तत् भवति हेतुः अपादानं, तदपादानं स्यात्। अत्र पश्यतु, पटः भवति इति जनिकर्ता, पटः भवति इति पटः जनिकर्ता। तत् कस्मात् भवति, तस्य प्रकृतिः किमस्ति, हेतुः किमस्ति, तन्तुः अस्ति। तस्मात् तन्तोः, तन्तुशब्दात् तस्य किं भवति, अपादानसंज्ञा भवति। अपादानसंज्ञा भवति इति कृत्वा तस्मात् पंचमी विभक्ति भवति। पंचमी विभक्ति भवति चेत् तत्र किं भवति, तन्तुभ्यः इति पंचमी बहुवचनं। तन्तुभ्यः इति तत्र पंचमी बहुवचनं भवति। तन्तुभ्यः जायते इति अस्ति। तत्र जायमानस्य हेतुः अपादानं स्यात् इति अपादानसंज्ञा विधायकम् एकम् अपरं सूत्रं। तन्तुभ्यः पटः भवति। अत्र जायमानः पटः, तस्य हेतुः तन्तवः, अतः तन्तवः अपादानं, ततः पंचमी भवति इत्यर्थः। तर्हि जनिकर्तुः प्रकृति इति अस्ति। तत्र पश्यतु, तन्तुभ्यः पटः भवति इत्युक्ते तन्तुभ्यः पटो जायते इत्यर्थः। तन्तुभ्यः पटो भवति इत्यस्य अर्थः दत्तः, तन्तुभ्यः पटः जायते इत्यर्थः। एवं मुख्यतः द्वित्राः विषयाः अत्र सिद्धान्तकौमुद्यां, वैयाकरणसिद्धान्तकौमुद्याम् इतोपि अधिकसूत्राणि अधिकनियमाः सन्ति। परन्तु यद्वयं फॉलो कुर्मः अत्र कारकमिति पुस्तके एतासां चतुर्णां विषये अत्र प्रतिपादनमस्ति। तत्र किं किम् अस्ति, ध्योमपायपादानम् इति सूत्रं मुख्यं, तस्य अपादाने पंचमी। तदनन्तरं जुगुप्सा विराम प्रमादार्थानाम् उपसंख्यानम् इति वार्तिकम्। तदनन्तरं भित्रार्थानां भयहेतुः इति सूत्रम् आख्यातोपयोगे जनिकर्तुः प्रकृति इति एतावन्ति सूत्राणि तत्र कारकविभक्तिविषये उक्तानि सन्ति। अन्यानि कानिचन सूत्राणि सन्ति, तत् कालान्तरे वयं पठामः। तत्र इदानीम् एतावदुक्त्वा वयम् अग्रे गच्छामः। अग्रिमः विषयः अस्ति उपपदपञ्चमी इति विषयः, अर्थात् कारकपञ्चमी इति विषयः अत्र समाप्तः। उपपदपञ्चमी इति द्विधा विभज्यते। उपपदपञ्चमी इति एकः मुख्यभागः, कर्मप्रयोजनीयता अपि अस्ति। कर्मप्रयोजनीयसंज्ञाविषये, कर्मप्रयोजनीयसंज्ञायोगे पञ्चमी भवति इति वयं द्वितीयसन्दर्भे वयं पठितवन्तः। कर्मप्रयोजनीय इति काचित् संज्ञा अस्ति, सा संज्ञा भवति कर्मप्रयोजनीयशब्दाः समीपं भवन्ति तर्हि तत्र द्वितीया विभक्तिरपि भवितुमर्हति, पंचमी विभक्तिरपि भवितुमर्हति, सप्तमी विभक्तिरपि भवितुमर्हति। तर्हि उपपदपञ्चमी इति विषयः अपि अस्ति। तर्हि अस्माकं तत्र चर्चायाः विषयः उपपदपञ्चमी इति अस्ति। तत्र कानिचन उदाहरणानि दत्तानि सन्ति। तत्र कानिचन उदाहरणानि सन्ति। तत्र प्राध्यापकात् प्राचार्यः अन्यः, न्यायाधीशात् न्यायवादी भिन्नः, अर्जुनात् कार्तवीरार्जुनः इतरः, सर्वेभ्यः वीक्षणः एषः। अनन्तरं ननु सप्तभ्यः पदार्थेभ्यः तमः अर्थान्तरं। तत्र पुनः ग्रामात् आरात् वनम् अस्ति, संस्कृतात् ऋते संस्कृतिः दुर्ज्ञेया, ग्रामात् उत्तरः विद्यालयः, वैशाखात् पूर्वः चैत्रः इति एतानि उदाहरणानि। तत्र बहूनि पदानि तत्र किमस्ति, पञ्चमी विभक्तौ सन्ति। प्राध्यापकात्, न्यायाधीशात्, अर्जुनात्, सर्वेभ्यः, सप्तभ्यः पदार्थेभ्यः, ग्रामात्, संस्कृतात्, अत्रापि ग्रामात्, अत्र वैशाखात् इति पश्यतु। अत्र सर्वत्र उपपदानुसारं तत्र पञ्चमी विभक्ति अस्ति। तत्र नियमः अस्ति, एतेषां शब्दानां योगे तत्र किं भवति इति अस्ति, पञ्चमी विभक्ति भवति उपपदे। किं किम् अस्ति तत्र एकः नियमः, अन्य आरादितर ऋते दिक् शब्द अंचु उत्तरपदा जाहि युक्ते इति अस्ति। अंचु उत्तरपदा इति अस्ति, क्षम्यताम्।
अंजु उत्तरपद इति अस्ति, तत्र अंज उत्तरपद नास्ति, अंजु उत्तरपद इति दीर्घ उकारान्तः तत्र अस्ति। एवमस्ति तत्र अंजु उत्तरपद जाहि युक्ते इति। तत्र पश्यतु, एवं केचन शब्दाः, के शब्दाः सन्ति इति वयं पश्यामः। एतेषां शब्दानां योगे तत्र शब्दाः दत्ताः सन्ति। अन्य, आरात्, इतर, ऋते, दिक्शब्द, अंचु उत्तरपद, अंचु उत्तरपद, अनन्तरं किमस्ति, के शब्दाः इतोपि सन्ति। अंचु उत्तरपद आच्, आहि, एतेषाम् एवं भवति। इत्येतैः योगे पंचमी विभक्ति भवति। अत्र तत्रापि एवमस्ति। तत्र कश्चन विशेषः अस्ति। तत्र अन्य इति अस्ति, अन्य इति शब्दः अस्ति। अन्य इत्यस्य अर्थग्रहणं कर्तव्यं, तेन तत् पर्यायाणामपि प्रयोगे पंचमी भवति इति अस्ति। तद् एवमस्ति, अन्यशब्दस्य अर्थग्रहणं, शब्दमर्यादा नास्ति, तत्र अर्थग्रहणं कर्तव्यम्। इत्युक्ते केवलम् अन्य इति शब्दस्य प्रयोगे एव उपपदपञ्चमी भवति इति नास्ति। अन्यशब्दस्य प्रयोगे तदर्थकशब्दानां प्रयोगे च किं भवति, पंचमी विभक्ति भवति। यदा उदाहरणाय अन्यः, भिन्नः, इतरः इत्यादि, तस्मादेव तत्र इतरशब्दः विशेषतया दत्तः, तद् अवगमयितुमेव। अर्थात् तत्र स्पष्टार्थं यदा अन्यथा अन्यशब्दः दत्तः अस्ति तत्र सूत्रे, तदनन्तरम् इतरशब्दः अपि तत्र दत्तः अस्ति, तर्हि किमर्थं शब्दद्वयम्? अन्यशब्दस्य प्रयोगे पंचमी भवति, तेन सह अन्य अर्थकशब्दानाम् अन्य इति शब्दस्य पर्यायाणां प्रयोगे अपि तत्र पंचमी विभक्ति भवति चेत्, पुनः इतर इति शब्दस्य विशेषतया प्रयोगः किमर्थम् इति प्रश्नः ज्ञातं खलु। अन्यशब्दस्य प्रयोगे पंचमी भवति, तत्पर्यायाणां प्रयोगेपि पंचमी भवति, इतरशब्दः तत्पर्यायः, तर्हि पुनः इतरशब्दस्य प्रयोगः किमर्थम् इति चेत् तत्र स्पष्टार्थम् इति ज्ञेयम्। स्पष्टार्थम् इति ज्ञेयम् इति अस्ति। स्पष्टार्थम् इति ज्ञेयम् इत्युक्ते तत्र किमस्ति? स्पष्टार्थम् इत्युक्ते एतदेव अस्ति, अर्थात् इतरग्रहणं प्रपञ्चार्थम् इति। तत्र अन्येषां शब्दानामपि योगः तत्र प्रयोगः भवति इति दर्शयितुम् आचार्यः तत्र तस्य शब्दस्य प्रयोगं कृतवान् इति, इतरशब्दस्यापि तत्र प्रयोगः कृतः इति तस्य आशयः। तत्र एतेन किं भवति, तत्र केवलम् एतस्य न, कस्य कस्य भवति, अन्यशब्दस्य प्रयोगे अपि उपपदपञ्चमी भवति, अन्येषां तत्पर्यायाणां प्रयोगे अपि तत्र किं भवति, उपपदपञ्चमी भवति इत्यर्थः। तर्हि उदाहरणं पश्यामः एकैकं वयम् इदानीं। तत्र पश्यतु, तत्र प्राध्यापकात् अनन्तरम् अर्थान्तरम् इति। अर्थान्तरम् इत्युक्ते ननु सप्तभ्यः पदार्थेभ्यः तमः अर्थान्तरम् इति पञ्चसु वाक्येषु। इत्युक्ते कानि कानि वाक्यानि? प्राध्यापकात् प्राचार्यः अन्यः, न्यायाधीशात् न्यायवादी भिन्नः अन्यः, भिन्नः अर्जुनात् कार्तवीरार्जुनः इतरः इति तृतीयः इतरः। तदनन्तरं पुनः किमस्ति, सर्वेभ्यः वीक्षणः एषः, किञ्चित् भिन्नः एषः इत्यर्थे तत्र प्रयोगः, तत्र वीक्षणः इति प्रयोगः। तदनन्तरं पुनः ननु सप्तभ्यः पदार्थेभ्यः तमः अर्थान्तरम् इत्यत्र तत्रापि अस्ति, सप्तभ्यः पदार्थेभ्यः ततः अर्थान्तरम् इति तत्र ननु इति शब्दस्य प्रयोगेण भवति एतत्। तत्र एवमस्ति, अत्र एतेषां सर्वेषामपि इतर इति प्रयोगे तत्र प्रयोगः कृतः अस्ति, अथवा अन्यार्थे प्रयोगः कृतः अस्ति। तस्मात् तत्र सर्वेभ्यः शब्देभ्यः तत्र समीपे यः शब्दः भवति तस्मात् पञ्चमी श्रूयते इति। पश्यतु, प्राध्यापकात् अर्थान्तरम् इति पञ्चसु वाक्येषु
अन्यार्थकशब्दयोगात् पञ्चमी श्रूयते इति स्पष्टम्। तावत्पर्यन्तं पञ्चवाक्येषु एवमस्ति इति तस्य स्पष्टार्थम् इति तदुक्तम्। इदानीं पुनः तत्र यदा तत् प्राध्यापकात् इति अर्थान्तरपर्यन्तम् अन्यशब्दस्य प्रयोगः अपि अस्ति, अन्यपर्यायाणां प्रयोगः अपि अस्ति इति स्पष्टता जाता, रैट्। इतर, भिन्न, ननु इत्यादि इत्यादि तत्र यत्किमपि उक्तं तत्सर्वम् इतरार्थ अन्यार्थकशब्द अन्यपर्यायवाचकाः शब्दाः तावत्पर्यन्तम्। तदनन्तरं पुनः तत्र तत्र अन्य आरात् इति द्वितीयः शब्दः। अन्य अनन्तरम् आरात् इति। आरात् इत्यस्य उदाहरणमस्ति ग्रामात् आरात् वनम् अस्ति इति प्रयोगः। ग्रामात् आरात् वनम् अस्ति। आरात् इत्युक्ते दूरम् इत्यपि अर्थः अस्ति, समीपं वा इत्यर्थः अस्ति। आरात् इत्यस्य दूरार्थकेपि आरात् इति शब्दस्य प्रयोगः अस्ति, समीपार्थे भी आरात् इति शब्दस्य प्रयोगः अस्ति। तस्मात् तत्र ग्रामात् आरात् वनमस्ति इत्युक्ते ग्रामात् दूरं वनमस्ति इत्यपि अर्थः अस्ति, ग्रामात् समीपं वा वनमस्ति इत्यपि अर्थः अस्ति तत्र। तस्मादेव तत्र आरात् इति शब्दस्य प्रयोगः कृतः। आरात् इत्युक्ते दूरं समीपं वा। तस्य आरात् इति शब्दस्य योगेन ग्रामात् इति पञ्चमी। पश्यतु ऋते अन्य आराद् ऋते। ऋते इत्यस्य उदाहरणमस्ति संस्कृताद् ऋते संस्कृतिः दुर्ज्ञेया। अवगन्तुं न शक्यते इत्यर्थः। तत्र ऋते इति शब्दयोगेन संस्कृताद् इति पञ्चमी। ऋते इति शब्दयोगेन संस्कृताद् इति पञ्चमी। संस्कृतं विना संस्कृतिः दुर्ज्ञेया इत्यर्थः। ऋते इत्यस्य अर्थः अस्ति विना इति अस्ति। पश्यतु अग्रिमम् उदाहरणं ग्रामात् उत्तरः विद्यालयः। उत्तरः तत्र उत्तरः इति शब्दः दिक् शब्दः। दिक् शब्दः अस्ति खलु, उत्तरः दक्षिणः इत्यादि दिग्वाचकशब्दः। तर्हि ग्रामात् उत्तरः विद्यालयः इत्यत्र ग्रामावधिकः उत्तरदिग्वर्ती विद्यालयः इत्यर्थः। ग्रामावधिकः उत्तरदिग्वर्ती विद्यालयः इत्यर्थः। दिक्शब्दाः नाम तत्र किमस्ति? दिक्शब्दाः नाम रूढ्या दिग्विशेषवाचकाः पूर्वादयः, कालवाचकाः पूर्वादयः च इति उभयमपि तत्र भवति। तत्र उभयमपि तस्य उभयस्यापि ग्रहणं भवति। रूढ्या दिग्विशेषवाचक दिक्शब्दाः नाम रूढ्या दिग्विशेषकाः पूर्वादयः, कालवाचकाः पूर्वादयः च इति द्वयोः अपि ग्रहणं तत्र कर्तव्यम् इत्यर्थः। तत्र तदनन्तरं पुनः वयम् अग्रे गच्छामः। वैशाखात् पूर्वः चैत्रः इति तत्र पूर्वशब्दस्य प्रयोगः कृतः अस्ति। वैशाखात् पूर्वः चैत्रः इत्यत्र पश्यतु, तत्र कालवाचकस्यापि अस्ति। वैशाखावधिकः पूर्वकालभवः चैत्रः इत्यर्थः। कालवाचकशब्दानां प्रयोगेपि एवं भवति। उभयमपि तत्र अस्ति। तस्य उभयोरपि दिक्शब्दाः नाम इति तत्र दिक्शब्दस्य व्याख्यानं दत्तं। केवलं दिग्वाचकशब्दाः न, दिक्शब्दाः इत्युक्ते रूढ्या दिग्विशेषवाचकाः पूर्वादयः, कालवाचकाः पूर्वादयः च इति उभयोरपि ग्रहणं तत्र कर्तव्यम् इति अस्ति। वैशाखात् पूर्वः चैत्रः इत्युक्ते वैशाखावधिकः पूर्वकालभवः चैत्रः इति अर्थः। वैशाखपर्यन्तं चैत्रः भवति इत्यर्थः। तदनन्तरं पुनः वयम् अग्रे गच्छामः। तत्र अवयववाचिनां पूर्वादीनां योगे पञ्चमी न भवति। यदा शरीरस्य अवयवः तत्र पञ्चमी न भवति। तत्र यदा पूर्वं कायस्य, तत्र पश्यतु कायस्य शरीरस्य पूर्वभागः इति तत्र अस्ति। अवयववाची अस्ति तत्। तत्र कायस्य पूर्वमिति अवयवस्य विवरणम्। अवयववाचिनां पूर्वादीनां योगे पञ्चमी न भवति। यथा पूर्वं कायस्य, तत्र कायात् पूर्वम् इति उदाहरणमस्ति। किमर्थं पूर्वभागः इत्यत्र पूर्वं कायस्य इत्येव भवति, तत्र पञ्चमी विभक्ति न भवति इत्यपि तत्र विशेषतया आचार्यः तत्र कथितवान्। तदनन्तरं
एकः प्रयोगः शरीरस्य पूर्वावयवः इत्यर्थः। अत्र पूर्वशब्दः अवयववाची, अत्र पूर्वशब्दः अवयववाची, अतो न पञ्चमी। अंचु उत्तरपदः, अंचु उत्तरपदः इति तत्र प्राक् प्रतीक् इत्यादि शब्दाः भवन्ति। ते शब्दाः अंचु प्रत्ययान्तशब्दाः। अंचु इति एक अंचु प्रत्ययान्तः, अंचु इति प्रत्ययः भवति। तत्र अंचु उत्तरपदं, क्षम्यताम्, अंचु उत्तरपदम् इति भवति। अंचु उत्तरपदस्य उदाहरणानि एतानि सन्ति। तद् किञ्चित् विशिष्टप्रयोगाः सिद्धान्तकौमुदी मध्ये पठितुं शक्नुमः। ग्रामात् प्राक् इत्यादि प्रयोगाः, प्राक् प्रतीक् इत्यादि। आच् प्रत्ययान्तस्य उदाहरणमस्ति। तत्र किं ग्रामात् दक्षिणा इति, दक्षिणा इत्यादि, ग्रामात् दक्षिणा इत्यादि तत्र शब्दाः भवन्ति। ते शब्दाः आच् प्रत्ययान्ताः शब्दाः। तत्र केचन विशिष्टप्रयोगः अस्ति। तत्र एवमस्ति, यदा तत्र आच् इत्युक्ते आच् इत्यस्य प्रयोगे इति अर्थः न भवति। तत्र तत्र व्याकरणशास्त्रे एकः नियमः अस्ति। प्रत्ययग्रहणे तदन्तग्रहणम् इति अस्ति। यदा आचार्यः एतस्य प्रत्ययस्य प्रयोगे एवं भवति इति उच्यते, तर्हि केवलं सफिक्स् इति प्रयोगः तु न भवति। केवलं प्रत्ययस्य प्रयोगः कुत्रापि न भवति। तत्र प्रत्ययान्तस्य ग्रहणं कर्तव्यम्। अर्थात् सः प्रत्ययः अन्ते यस्य शब्दस्य भवति तस्य ग्रहणं कर्तव्यं, न तु कस्य ग्रहणं। केवलं प्रत्ययस्य प्रयोगः नास्ति। यदा राम सु इति प्रथमा एकवचनं, राम इति शब्दः, सु इति प्रत्ययः, तर्हि केवलं सु इति प्रत्ययस्य प्रयोगः तु कदापि न भवति। केवलं यदा यदा तव्यप्रत्ययः, तव्यप्रत्ययस्य केवलं तव्यप्रत्ययस्य प्रयोगः न भवति। तत् केनापि धातुना सह भवति। तद्वदेव, तस्मादेव प्रत्ययग्रहणम् यदि भवति सूत्रे, तर्हि प्रत्ययान्तस्य ग्रहणं कर्तव्यं। सः प्रत्ययः यस्य शब्दस्य अन्ते भवति तस्य ग्रहणं कर्तव्यम् इति नियमानुसारं। यदा तत्र एतत् सर्वम् अस्माभिः आच् इति अस्ति, आहि इति अस्ति, एतत् सर्वं तत्र विशेषतया तत्र ज्ञातव्यमस्ति इत्यर्थः। तर्हि आहि इति अंचु उत्तरपदस्य तु अस्माभिः दृष्टं। तत्र तदनन्तरम् आच् आहि इति प्रत्ययद्वयम्। आच् इति एकः प्रत्ययः, आहि इति अपरः प्रत्ययः। तत्र प्रथमम् एतस्य उदाहरणमस्ति। तत्र किमस्ति, एकक्षणम्, आच् प्रत्ययान्तस्य ग्रामात् दक्षिणा इति उदाहरणमस्ति। ग्रामात् दक्षिणा इत्यत्र एवमस्ति, दक्षिण इति शब्दस्य दक्षिण दक्षिण अदूरभवात् इत्यर्थः अस्ति। अर्थात् तत्र दक्षिण, अत्र समीपं, दक्षिणभागे इति, दक्षिणभागे अत्र समीपम् इत्यर्थे तत्र एकं सूत्रमस्ति। तत्र आच् इति दक्षिणशब्दात् आच् इति प्रत्ययः विधीयते। दक्षिणादाच् इति एकः नियमः अस्ति, सूत्रमस्ति। दक्षिणादाच् इति सूत्रमस्ति। तेन सूत्रेण तत्र आच् इति प्रत्ययः भवति। तत्र पुनः तस्मात् दक्षिणा इति रूपं भवति, दक्षिणा इति रूपं भवति। इत्युक्ते तस्य अर्थः कः? ग्रामस्य दक्षिणभागे इत्यर्थः। ग्रामात् दक्षिणा इत्युक्ते ग्रामस्य दक्षिणभागे इत्यर्थः। तत् सः शब्दः, दक्षिणा इति शब्दः आच् प्रत्ययान्तः शब्दः, आच् प्रत्ययान्तः शब्दः। तस्य उदाहरणमस्ति तत्। एवमेवम् आहि इति प्रत्ययः अपि अस्ति, आहि इति प्रत्ययः अपि अस्ति दक्षिणशब्दात्। तत्र आहि च दूरे इति नियमः, आहि च दूरे इति एकं सूत्रम्। एतानि सूत्राणि सिद्धान्तकौमुद्याम् अस्ति, भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति। यदा प्रथमसूत्रम् अहं किम् उक्तवान्, दक्षिणादाच् इति सूत्रम् उक्तवान्। यदा पश्यतु, दक्षिणादाच् इति सूत्रमस्ति, पश्यन्तु। एतत् दक्षिणशब्दः यदा दिशा उत स्थानम् एतेषु अर्थेषु प्रयुज्यते, तदा सत्यसप्तम्यन्तात् प्रथमान्तात् च रूपात् आच् प्रत्ययः स्वार्थे विधीयते इति तत्र नियमः अस्ति इति एकं पश्यतु। एतस्य प्रक्रिया अपि अत्र अस्ति। दक्षिणस्यां दिशि इत्यर्थः, दक्षिणा, एतत् दक्षिणा इति शब्दः। एवम् अन्ये शब्दाः ज्ञातव्याः। एवम् अपरम् अस्ति, किम् अस्ति अपरं, यदा आहि इति अस्ति, आहि इत्यस्यापि दर्शयामि। एतत् पश्यतु, आहि
इति तत्रापि पश्यतु आहि च दूरे इति सूत्रमस्ति। आहि च दूरे दक्षिणशब्दः यदा दूरस्था दिशा उदा दूरस्थं स्थानमित्यर्थयोः प्रयुज्यते तदा तस्य सप्तम्यन्तात् प्रथमान्तात् च पश्यतु एवं दक्षिण आहि उभयत्रापि आ इति अत्र प्रथमम् आच् इत्यस्य दक्षिणा इति भवति। आहि प्रत्ययः भवति चेत् दक्षिणाहि इति भवति। अर्थः समानः दक्षिणाहि इति भवति इति एतत् सूत्रं भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति। एतस्य प्रमाणम् एतत् प्रत्ययविधायकसूत्राणि यदा आहि इति आहि च दूरे इति सूत्रेण प्रत्ययविधानं भवति। अपरस्य सूत्रस्य आच् इति दक्षिणादाच् इति सूत्रेण तत्र विवरणं भवति इति एतद्विषयद्वयं तत्र अस्माभिः द्रष्टव्यमासीत् इति एतेन तत्र किं भवति न एतत् तत्र पूर्वोक्तसूत्रं किं सूत्रं यदा अन्य आराधितर इति नियमः तावत्पर्यन्तं तस्य नियमः अस्ति। वयम् अग्रे गच्छामः। अत्र पश्यतु अत्र एकः प्रयोगः अस्ति। बाल्यात् प्रभृति पञ्चवादने उत्तिष्ठति मासात् आरभ्य मेघः वर्षति इति प्रयोगद्वयं तत्र वाक्यद्वयमस्ति। किं बाल्यात् प्रभृति मासात् आरभ्य इति तत्र वाक्यद्वयं। तत्र किमस्ति इति यदा प्रभृति आरभ्य इत्यादि शब्दानां योगे तत्र पञ्चमी भवति इति नियमः। प्रभृति इत्यादि शब्दानां योगे तत्र किं भवति पञ्चमी विभक्ति भवति उपपद पञ्चमी भवति। तर्हि तस्य किं प्रमाणं तस्य कृते इति चेत् तस्य कृते तत्र विशेषतया सूत्रं किमपि नास्ति। सर्वत्र सूत्रेण वा वार्तिकेन वा वक्तव्यम् इति नास्ति। आचार्यस्य कुत्रचित् आचार्यस्य प्रयोगः अपि प्रमाणं भवति। आचार्यस्य प्रयोगः अपि कुत्रचित् प्रमाणं भवति। तस्य उदाहरणमस्ति एतत्। आचार्यः भाष्ये एकं वाक्यं लिखितवान्। किं वाक्यं लिखितवान् एवमस्ति। कार्तिक्याः प्रभृति इति एकः प्रयोगः। कार्तिक्याः प्रभृति इति अत्र प्रभृतिशब्दयोगे आचार्यः कार्तिक्याः इति पञ्चमी प्रयोगं कृतवान्। प्रभृति इति शब्दस्य योगे कार्तिक्याः इति शब्दस्य प्रयोगं पञ्चमी विभक्तौ कृतवान्। तस्मात् किं ज्ञातव्यं प्रभृत्यर्थयोगे पञ्चमी भवति इति। प्रभृति इति शब्दस्य अनन्तरं तस्य अर्थस्य योगे तस्य पर्यायशब्दाः ये भवन्ति तेषां तस्य प्रभृति इत्यस्य पर्यायशब्दानां योगे अपि तत्र किं भवति उपपदपञ्चमी भवति। उपपदपञ्चमी भवति इति तत्र तस्मादेव अत्र पश्यतु अत्र प्रभृति इति शब्दस्य योगः अस्ति। तस्मात् अत्र बाल्यात् इति पञ्चमी विभक्ति। अत्र प्रभृति नास्ति अत्र आरभ्य अस्ति। परन्तु आरभ्य अपि प्रभृति इत्यस्य पर्यायशब्दः। प्रभृति आरभ्य पर्यायशब्दौ तर्हि मासात् आरभ्य मेघः वर्षति इति अत्रापि पञ्चमी विभक्ति। तत्र एतस्य वाक्यस्य विवरणम् अतः दत्तमस्ति। कार्तिक्याः प्रभृति इति भाष्यप्रयोगात् प्रभृत्यर्थयोगे पञ्चमी भवति। प्रभृत्यर्थयोगे इति कथनात् तत्र किम् अवगन्तव्यम् आरभ्य इत्यस्य योगेऽपि पञ्चमी भवति इति अवगन्तव्यम्। बाल्यात् प्रभृति पञ्चवादने उत्तिष्ठति। बाल्यम् अवधिम् आदाय पञ्चवादने उत्तिष्ठति। तद् अवधिः अस्ति। कदा आरभ्य प्रातःकाले पञ्चवादने उत्तिष्ठति तस्य अवधिः अस्ति। तत्र किं दर्शयति बाल्यं बाल्यकालादारभ्य प्रातःकाले पञ्चवादने उत्तिष्ठति इति तत्र इति अस्ति। मासादारभ्य मेघो वर्षति इति तस्य आशयः कः मासम् अवधिम् आदाय मेघः। यदा कोऽपि पृच्छति अरे कदा आरभ्य वर्षा अस्ति अरे मासादारभ्य मेघो वर्षति इति तत्र अवधिः अस्ति गत एकमासेन प्रतिदिनम् इव वृष्टिः अस्ति इति अत्र वृष्टिकालः चलति इति तस्य आशयः। मासादारभ्य मेघो वर्षति इत्यस्य आशयः
मासम् अवधिमादाय मेघः वर्षति इत्यर्थः। आरभ्य इत्यस्य योगे तत्र विशेषनियमः, आरभ्य इत्यस्य योगे द्वितीया अपि भवति। तत् कथम्? आरभ्य इत्यस्य सर्वेषां न, केवलं तेषु गणे प्रभृति पर्यायेषु केवलम् आरभ्य इत्यस्य प्रयोगे किं भवति? द्वितीया विभक्तिरपि भवति। आरभ्य इति वयं यदा मासमारभ्य इत्यपि प्रयोगः शुद्धः, मासादारभ्य इति प्रयोगः अपि शुद्धः। तत्र किमर्थं? तस्य प्रमाणं किम् इति चेत् तत्र पश्यतु, अवीचीम् आरभ्य इति भाष्यप्रयोगः। अवीचि शब्दः, अवीचीम् आरभ्य इति एकः प्रयोगः कुत्र अस्ति? भाष्ये अस्ति। तत्र भाष्ये एवं प्रयोगः अस्ति इति कृत्वा तत्र किं ज्ञातव्यम् अस्माभिः? तस्य प्रयोगेपि साधुत्वम् अस्ति। अर्थात् तत्र तत्र किमस्ति? तस्य प्रयोगे अर्थात् आचार्यस्य प्रयोगः पुनरपि अत्रापि विषयः स एव, पुनरपि अत्र आचार्यस्य प्रयोगः प्रमाणमस्ति। अर्थात् आचार्यः प्रयोगं कृतवान् अवीचिः इति, अवीचिः इति शब्दात् तत्र किं कृतवान्? नास्ति वीचिः, नास्ति वीचिः इत्यर्थे। वीचिः नाम प्रकाशः, वीचिः नाम सूर्यवीचिः, सूर्यस्य प्रकाशः, न वीचि अवीचि। अवीचिम् आरभ्य इति प्रकाशः सुखं वा, अवीचिम् आरभ्य इति अस्ति तत्र प्रयोगः। तत्र तर्हि आचार्यः कथं तत्र प्रयोगं कृतवान्? आरभ्य इति द्वितीया अस्ति खलु तत्र अवीचिम् इति। तस्मात् अस्माभिः किं ज्ञातव्यम्? एतस्य आरभ्य इत्यस्य प्रयोगे अपि तत्र किं भवति? तत्र द्वितीया विभक्तिरपि भवितुम् अर्हति इति। तेन सूर्योदयमारभ्य अस्तमयात् जपति इति सिद्धम्। अर्थात् सूर्योदयादारभ्य अस्तमयात् इति उभयत्रापि तत्र किमस्ति? पञ्चमी विभक्ति अस्ति। सूर्योदयमारभ्य अस्तमयात् जपति इति उभयत्रापि तत्र आरभ्य इत्यनेन योगे तत्र किं भवति? पञ्चमी विभक्ति भवति इत्यर्थः। आरभ्य इत्यनेन योगे पञ्चमी विभक्ति भवति, अनन्तरं द्वितीया विभक्तिरपि भवति। पश्यतु, इति तत्र प्रयोगः अस्ति। तत्र प्रारंभं कृत्वा इत्यर्थे यदि भवति आरभ्य इति योगे, तर्हि सप्तमी अपि भवति। तत्र प्रारंभं कृत्वा इत्यर्थे यदा कथं? पश्यतु, अत्र आरभ्य तस्यां दशमीं तु यावत् इति एकं वाक्यं। तत्र आरभ्य तस्यां दशमीं तु यावत् इति एकं वाक्यं। तस्यां प्रारंभं कृत्वा दशमी पर्यन्तं यावत् इत्यर्थः। तस्याम् इति किमपि तत्र सर्वनाम प्रयोगः अस्ति। तस्यां प्रारंभं कृत्वा इति, तस्याम् आरभ्य। तत्र पश्यतु, आरभ्य इत्यनेन योगे तस्याम् इति सप्तमी विभक्ति प्रयुक्ता। परन्तु तत्र आरभ्य इत्यस्य कः अर्थः? तत्र प्रारंभं कृत्वा इत्यर्थः, दशमी पर्यन्तं। फ्रम् टु इति यदा प्रयोगः भवति तदारभ्य इति। तस्याम् आरभ्य दशमीं तु यस्यावत् इति, तस्यां प्रारंभं कृत्वा दशमी पर्यन्तं यावत् इति तस्य आशयः। तत्र आरभ्य इत्यस्य प्रारंभं कृत्वा इति। तर्हि पश्यतु, आरभ्य इत्यस्य पञ्चमी, उपपद पञ्चमी अपि भवति, उपपद द्वितीया अपि भवति, उपपद सप्तमी अपि भवति। परन्तु प्रथमद्वये समानार्थे आरभ्य इत्यस्य तत्र आरभ्य इत्यस्य साक्षात् आरभ्य इत्यर्थे कुतः भवति? द्वितीया पञ्चमी भवति, तदनन्तरम् आरभ्य इत्यस्य प्रयोगे द्वितीया अपि भवति। अत्र प्रारम्भं कृत्वा इति कश्चन अर्थभेदः अस्ति। ईषद् मात्रम् अर्थे कश्चन छायाभेदः अस्ति अर्थस्य। अग्रे गच्छामः। गृहात् बहिः कुतः तिष्ठसि इति एकं वाक्यं। गृहात् बहिः कुतः तिष्ठसि इति। तत्र पश्यतु, गृहात् इति पञ्चमी। केन कारणेन? बहिः इति तत्र शब्दः। बहिः इत्यस्य योगः तत्र अस्ति। बहिः इत्यस्य योगे तत्र किं भवति? तत्र पञ्चमी विभक्ति भवति। पञ्चमी विभक्ति भवति। अप परि बहिरञ्चवः पञ्चम्याः इति सूत्रं। पश्यतु, अप परि
बहिरञ्जवः पञ्चम्याः इति सूत्रं। तत्र केचन शब्दाः दत्ताः सन्ति। के शब्दाः सन्ति तत्र इति पश्यतु भवन्तः। अप अस्ति, परि अस्ति, तदनन्तरं तत्र के शब्दाः बहिस् अस्ति, अञ्चु इत्येते पञ्चम्यन्तेन वा समस्यन्ते इति अस्ति। तत्र सूत्रार्थः एवमस्ति। अप परि अञ्जवः पञ्चम्या इति अस्ति। तत्र एतेषां योगे पञ्चमी विभक्ति भवति। पञ्चम्या समस्यते इति अस्ति। यथा वनाद् बहिः, वनाद् बहिः समासः भवति। वनाद् बहिः इत्यत्र बहिर्वनम् इति समासः भवति। अनेन सूत्रेण किं भवति? पञ्चम्यन्तेन सह बहिः इति शब्दस्य समासविधानात्, पञ्चम्यन्तशब्दस्य समासात् विधानात् ज्ञायते यत् बहिर्योगे पञ्चमी भवति इति। कथमस्ति? अत्र अस्मिन् सूत्रे किम्, अनेन सूत्रेण किं विधीयते? पञ्चम्यन्तेन सह बहिः इति शब्दस्य समासविधानम् अस्ति। पञ्चम्यन्ते शब्देन बहिः इत्यस्य समासः। तर्हि तस्य आशयः कः? बहिः इत्यस्य योगे पञ्चमी भवति इति आशयः स्वीकरणीयः इति तस्य अर्थः। अर्थात् अपपरिपञ्चम्य इति समासविधायकं सूत्रमस्ति। तेन सूत्रेण उपपदपञ्चमी विधीयते इति नास्ति। तद्भिन्नविषयः। अपपरिरञ्जवः पञ्चम्या इति सूत्रस्य अर्थः तु किमस्ति? अप परि बहिस् अञ्चु इत्येते पञ्चम्यन्तेन वा समस्यन्ते इति अस्ति। इत्युक्ते बहिः शब्दस्य योगे पञ्चमी भवति, पञ्चम्यन्तशब्दः भवति। अन्यथा तु एतत् सूत्रं कथं भवति? एतत् सूत्रस्य सार्थकता न भवति। यदि बहिः शब्दः पञ्चम्यन्तशब्देन एव सह न भवति चेत् कथं समासः भवति? तर्हि आचार्यस्य सूत्रं तु गतं, तस्य कार्यं न भवति। तर्हि अस्माभिः ज्ञातव्यं तत्र किमस्ति? बहिः शब्दयोगे पञ्चमी भवति। बहिर्योगे पञ्चम्याः विधायकसूत्रस्य अभावेन पूर्वोक्तात् ज्ञापकात् बहिर्योगे, कारणं बहिः शब्दयोगे पञ्चमी इति विशेषतया सूत्रं नास्ति। बहिः शब्दयोगे पञ्चमी, पञ्चमी अस्ति तद्वयं जानीमः, कारणं प्रयोगः लोके एवमेव अस्ति। बहिः शब्दयोगे पञ्चमी प्रयोगः तु अस्त्येव, तत्रैव अस्ति, तदेव अस्ति। परन्तु तस्य कृते नियमः कः? तस्य कृते उपपदविधायकं सूत्रमस्ति वा? नास्ति। तस्य कृते सूत्रं नास्ति। तर्हि तस्य कृते प्रमाणं किमस्ति? तस्य कृते प्रमाणम् एतदस्ति, एवम् आचार्यः समासविधायकसूत्रम् उक्तवान्। एतत् समासविधायकसूत्रं। तर्हि समासविधायकसूत्रे आचार्यः उक्तवान् किम्? अपापरि बहिस् अञ्चु इत्येते पञ्चम्यन्तेन वा समस्यन्ते। तर्हि तत्र पञ्चम्यन्तेन सह भवति इति अस्माभिः स्वीकरणीयं। तदेव बहिर्योगे पञ्चम्याः विधायकसूत्रस्य अभावेन पूर्वोक्तात् ज्ञापकात् बहिर्योगे पञ्चमी भवति इति अस्माभिः ज्ञापकरूपेण तत् स्वीकरणीयम्। आचार्यस्य प्रयोगः तत्र ज्ञापकम्, अर्थात् एतेन एवं भवति इति अस्माभिः स्वीकर्तव्यम् इत्यर्थः। केवलं पञ्चमी इत्यपि नास्ति, कुत्रचित् षष्ठी अपि दृश्यते। तत्र एकम् उदाहरणं, करस्य करभो बहिः इति कुत्रचित् अस्ति, तस्य करस्य इति प्रयोगः कृतः। तर्हि बहिः शब्दयोगे तत्र किमस्ति? षष्ठी विभक्तेः अपि प्रयोगः कुत्रचित् दृश्यते इति। तत्र किं करणीयं भवति? ज्ञापकसिद्धं न सर्वत्र इति परिभाषाम् अवलम्ब्य षष्ठी साधनीया इति तेषाम् आशयः। तत्र ज्ञापकसिद्धमस्ति, अर्थात् पूर्वप्रकारेण ज्ञापकमित्युक्ते किमस्ति? ज्ञापकमित्युक्ते आचार्यः साक्षात् न प्रयुक्तवान्, परन्तु आचार्यस्य कुत्रचित् सूत्रे एतादृशप्रयोगं दृष्ट्वा तदनुसारं वयम् अन्यत्र नियमं कुर्मः। तादृशनियमः ज्ञापकनियमः इत्युच्यते। इत्युक्ते ज्ञापकानुसारम् आचार्यस्य प्रयोगः तत्र ज्ञापयति। किं ज्ञापयति? एवमेवं शक्यते इति वयं नियमं कुर्मः। सर्वदा एवम् आचार्येण वक्तव्यम् इति नास्ति। कुत्रचित् इमिटेशन्, एतदपि एकया दृष्ट्या इमिटेशन् अस्ति। आचार्यः एवं प्रयुक्तवान्, अस्माकम् आचार्यस्य उपरि विश्वासः। तस्मादेव शिक्षकैः सर्वदा शुद्धं भाषणीयम् इति उच्यते। अन्यथा किं भवति?
छात्राः एतत् नेचुरल् अस्ति एतत्, अर्थात् शिक्षकस्य मुखतः यदा आगच्छति तस्य सामान्यतः छात्राः किं कुर्वन्ति, इमिटेट् कुर्वन्ति। तर्हि आचार्यः यदि दुष्टं वदति तर्हि किं भवति, छात्राः अपि दुष्टं वदेयुः। तस्मात् आचार्यैः किं वदति, जागरूकैः भाव्यम्। आचार्यस्य मुखतः कदापि दुष्टं न भवेत्, अन्यथा तत् प्रमाणं भवति पुनः। तस्मात् तत्र बहु ध्यानं देयम् इत्यर्थः। तर्हि परन्तु तत्र एतादृश यः कोऽपि वा भवतु, आचार्यः किञ्चित् दुष्टं भाषते, तेषां कृतेपि आचार्यः किञ्चित् किञ्चित् रिलैक्सेशन् दत्तवान् अस्ति। तत्र ज्ञापकमस्ति, ज्ञापकनियमाः सर्वत्र पालनीयाः इति नास्ति। ज्ञापकनियमाः सर्वत्र ज्ञापकसिद्धं परिभाषाम् अवलम्ब्य षष्ठी साधनीया इति। तत्र एवमस्ति, तस्य कश्चन नियमः अस्ति, तद् एवमस्ति, ज्ञापकसिद्धं न सर्वत्र इति। अर्थात् सूत्ररूपेण यत् प्राप्तं तत्तु सर्वत्र करणीयमेव, वार्तिकेन यदस्ति तदपि करणीयमेव, अनथवा भाष्ये प्रयोगः अस्ति तदपि करणीयमेव। परन्तु कुत्रचित् एतादृशं ज्ञापकसिद्धं भवति खलु, आचार्यस्य प्रयोगानुसारं वयं कुर्मः इति। ज्ञापकसिद्धं न सर्वत्र इति नियमः। अर्थात् तस्य प्रयोगे एवं कठोरता नास्ति, कुत्रचित् रिलैक्सेशन् अस्ति, सर्वत्र तथा करणीयम् इति नास्ति। तस्मादेव तदपि एका परिभाषा अस्ति, सापि एका परिभाषा अस्ति। किं परिभाषा इत्युक्ते किमस्ति, परिभाषा इत्युक्ते अनियमे नियमकारिणी परिभाषा इति अस्ति। भवतां सर्वदा परिभाषा परिभाषा इति वदामि। परिभाषा इत्यस्य आशयः एवमस्ति, यत्र नियमः नास्ति, संशयः भवति, नियमः यत्र न भवति तस्मिन् स्थाने नियमं कारयति, तत् परिभाषा इत्युच्यते। अनियमे नियमकारिणी परिभाषा इति व्याकरणे। तर्हि ज्ञापकसिद्धम् एका परिभाषा अस्ति, ज्ञापकसिद्धं न सर्वत्र। ज्ञापकसिद्धं न सर्वत्र इत्युक्ते ज्ञापकरूपेण वयं यत् नियमं प्राप्तवन्तः तत् सर्वत्र पालनीयम् इति नास्ति इत्यर्थः। तस्मादेव तं परिभाषां स्वीकृत्य अस्माभिः करस्य बहिः इति वाक्यस्य साधुता साधनीया। ज्ञातं खलु, अन्यथा ज्ञापकसिद्धं तु कठोरनियमः अस्ति, ज्ञापकसिद्धनियमः न त्यक्तव्यः इति अस्ति चेत् करस्य बहिः इति प्रयोगः दुष्टः, रैट्। कारण ज्ञापकसिद्धं किमस्ति, बहिःशब्दयोगे पञ्चमी अस्ति, परन्तु अत्र बहिःशब्दयोगे षष्ठी दृश्यते। तर्हि षष्ठी दुष्टा वा, षष्ठी प्रयोगः दुष्टः वा? न। किमर्थं न? अत्र पञ्चमी प्रयोगः ज्ञापकसिद्धम् अस्ति। ज्ञापकसिद्धम् अस्ति चेत् तत् सर्वत्र करणीयम् इति नास्ति, कुत्रचित् तस्य अपवादः अपि दृश्यते इति तस्य आचार्यस्य कथनस्य आशयः। ज्ञापकसिद्धं न सर्वत्र इति अस्ति। यदा कुत्रचित् यदा भवतां मुखतः कुत्रचित् एवम् आगतं, वनस्य बहिः इति आगतं, अहं गृहस्य बहिः अस्मि भो इति उक्तम् इति चिन्तयतु। तर्हि वैयाकरणः अस्ति, फोन् तस्य अपरपार्श्वे वैयाकरणः अस्ति। तर्हि सः कदाचित् वदेत्, अरे भवान् किमर्थं बहिःशब्दयोगे तत्र षष्ठी विभक्तिं करोति, गृहात् बहिः इति वदतु इति वदति चेत् एतद् वाक्यं तस्मै श्रावयतु, ज्ञापकसिद्धं न सर्वत्र इति। तस्मात् षष्ठीप्रयोगः अपि शुद्धः। ग्रामस्य बहिः इत्यपि प्रयोगं कर्तुं शक्यते एतत् नियमानुसारं। यदा ग्रामात् बहिः इव ग्रामस्य बहिः इत्यपि प्रयोगः भवितुमर्हति, तत्र चिन्ता नास्ति इति एतत् आचार्यमतेन वयम् अवगच्छामः। तदनन्तरम् अग्रे गच्छामः। तत्र एवमस्ति, अग्रे पश्यतु, शनैः शनैः गच्छति आलस्यात् आलस्येन वा इति। कश्चन विद्यार्थी मण्डे मार्निङ्ग् प्राब्लम् अस्ति, प्रातःकाले सः विद्यालयं गन्तुं न इच्छति, शनिवासर रविवासरयोः अवकाशकालः। तर्हि सोमवासरे मण्डे सिक्नेस् इति वदति, तत् इंग्लिश् भाषायां सः प्रयोगः अस्ति, मण्डे सिक्नेस् इति भवति। प्रातःकाले ज्वरः इव भासते छात्रस्य, व्याकरणं पठितुम् आगच्छति तेषामपि भवति मण्डे सिक्नेस्।
विषयः अपि किञ्चित् कठिनः भवति। तदनन्तरं यदि यदि आचार्यः अपि नीरसं कथयन्ति चेत् तत्र एवमेवं भवति। तर्हि तद् सिक्नेस् भवति। तर्हि एवम् अस्ति, तर्हि तं बालकं प्रातःकाले विद्यालयं प्रेषयति इति चिन्तयतु। तर्हि सः कथं करोति? आलस्यात् शनैः गच्छति, अथवा आलस्येन शनैः गच्छति इति प्रयोगः। तत्र पञ्चमी विभक्तिरपि भवति, तत्र तृतीया विभक्तिरपि भवति इति अस्ति। तत्र किमस्ति? तत्र तत्र कश्चन गुणः तत्र अस्ति, गुणशब्दयोगः। तत्र नियमः अस्ति विभाषा गुणे अस्त्रियाम् इति। यत्र गुणवाचकशब्दः भवति, तत्र आलस्यात् तत्र इति गुणवाचकशब्दः अस्ति, आलस्यम् इति गुणवाचकशब्दः, गुणे हेतौ तादृशगुणवाचकशब्दः हेतुः भवति। तत्र पश्यतु, उदाहरणेन तस्य विवरणमस्ति। अत्र आलस्यमिति गुणवाचकः शब्दः, शनैः गमने आलस्यं हेतुः। शनैः गच्छति सः। किमर्थं शनैः गच्छति? तस्य पादवेदना अस्ति वा? किमपि नास्ति। तस्य पादवेदना किमपि नास्ति, परन्तु शनैः गच्छति सः। किमर्थम्? आलस्यम्। आलस्यमिति कश्चन गुणः अस्ति। गुणः इत्युक्ते सः गुणः नास्ति, गुणः अपि द्विप्रकारः। यदा तत्र 24 गुणाः रूप रस गन्ध स्पर्श इत्यादि गुणाः भवन्ति, तद् गुण इति टेक्निकल् टर्म् अस्ति। अन्यथा भवन्तः न चिन्तयन्तु। आलस्यमिति गुणः इति यः सः आचार्यः उक्तवान्, तस्मादारभ्य अद्य आरभ्य अहम् आलस्ये भवामि। किमर्थं? सः एकः गुणः अस्ति खलु। सः गुणः अर्थः नास्ति अत्र, गुणः इति भिन्नः अर्थः अत्र। हेतुः शनैः गमने आलस्यं हेतुः, अतः आलस्यात् पञ्चमी भवति। विकल्पेन विधानात् पञ्चम्याः अभावे वस्तुतः हेतुः अस्ति, हेतौ इति सूत्रेण तृतीया अपि भवति तत्र। कारणं वयं तत्र हेतु तृतीया इति वयं पूर्वं पठितवन्तः। हेतौ इति सूत्रेण दण्डात् घटः इत्यादि उदाहरणं वयं, दण्डेन घटः इत्यादि उदाहरणं वयं पूर्वं दृष्टवन्तः। तस्मात् एवं भवति। विकल्पेन विधानात् तत्र गुणवाचकशब्दस्य योगे तत्र गुणे हेतौ गुणः, कश्चन गुणः तत्र हेतुः भवति, तत्र पञ्चमी विभक्ति भवति। परन्तु स्त्रीलिङ्गे न भवति। यदि गुणः स्त्रीलिङ्गे अस्ति तर्हि तत्र न भवति। तत्र अतः हेतुतृतीयायाः विकल्पेन गुणं प्रति अपवादभूता पञ्चमी इति ज्ञेयम्। तत्र दण्डात् घटः इति प्रयोगः अस्ति। तर्हि दण्डात् घटः इति तत्र एवमस्ति। अत्र हेतुतृतीयायाः विकल्पेन गुणं प्रति तत्र किमस्ति? अपवादभूता पञ्चमी इति ज्ञेयम्। परन्तु कुत्रचित् दण्डात् घटः इत्यपि प्रयोगः दृश्यते। अयं प्रयोगः शुद्धः वा न वा इति चिन्तनीयः विषयः। किमर्थं? दण्डः गुणः नास्ति, दण्डः गुणः नास्ति। यत्र गुणे हेतौ पञ्चमी अस्ति। दण्डः हेतुः अस्ति। घटनिर्माणे दण्डः हेतुः अस्ति, परन्तु दण्डः किं नास्ति? गुणः नास्ति। दण्डः द्रव्यमस्ति। दण्डः इति द्रव्यमस्ति, न तु गुणः। परन्तु कुत्रचित् प्रयोगः श्रूयते एव, दण्डात् घटः इति प्रयोगः श्रूयते। तस्मात् प्रयोगः सः तत् वस्तुतः तस्मिन् सः प्रयोगः शुद्धः वा इति विषये किं करणीयमिति आचार्यः कथयति? चिन्तनीयः इति तत्र विषयः। किमर्थम्? यद्यपि घटस्य दण्डः हेतुः, तथापि गुणवाचकादेव पञ्चमी भवति इत्युक्तत्वात् पञ्चमी न। दण्डस्तु न गुणः, अतः दण्डेन घटः इत्येव प्रयोगः भवति। पुनः एतदपि पश्यतु, प्रज्ञायाः मुक्तिः इत्यपि न भवति। प्रज्ञायाः मुक्तिः इति प्रयोगः अपि न भवति। किमर्थं न भवति? तत्र प्रज्ञा इति स्त्रीवाचकशब्दः, स्त्रीलिङ्गे पञ्चमी न भवति। तत्र सूत्रे अस्ति अस्त्रियाम् इति। स्त्रीलिङ्गे तु पञ्चमी न भवति, परन्तु एवं तत्रापि एवं तत्र दृश्यते, श्रूयते, परन्तु स प्रयोगः अपि वस्तुतः सम्यक् नास्ति। यद्यपि प्रज्ञा गुणः अस्ति,
तत्र विपरीतमस्ति। प्रज्ञागुणः अस्ति, परन्तु मुक्तेः हेतुः च तदापि स्त्रीलिङ्गे न भवति इति नियमेन तत्र किं न भवति, स्त्रीलिङ्गे न इति न भवति, प्रज्ञायाः स्त्रीत्वात् इति। तत्र एतावत्पर्यन्तम् उपपदविभक्तिम् उक्त्वा वयम् अद्य अत्र तिष्ठामः। इदानीं महोदय, मम एकः प्रश्नः अस्ति। अस्तु। दण्डात् दशगुणं भवेत् इति एकं वाक्यमस्ति। आम्, तत्र चिन्ता नास्ति, तत्र तु अयम् अर्थः नास्ति खलु, हेतु अर्थः नास्ति खलु, तत्र अवधि अस्ति खलु, तत्र अवधि अस्ति। अवधि अस्ति चेत् चिन्ता नास्ति, दण्डात् दशगुणमस्ति इति अवधि अस्ति, अवधि भवति चेत् कापि चिन्ता नास्ति, तत्र दोषः नास्ति। परन्तु यत्र गुणः भवति चेत् तत्र न भवति। अत्र दण्डात् घटः इत्यत्र घटस्य निर्माणे दण्डः हेतुः इत्यर्थे प्रयुक्तः, तस्मिन् अर्थे सः प्रयोगः अशुद्धः। तस्मिन् अर्थे सः प्रयोगः कुत्र, हेत्वर्थे। भवता उक्तवाक्ये हेतु अर्थः नास्ति, भवतः उक्तार्थे अवधि अर्थः अस्ति। यत्र अवधि अर्थः अस्ति अपादानार्थे पञ्चमी भवत्येव, तत्र तु चिन्ता नास्ति। धन्यवादः महोदय। भवान् शान्तिमन्त्रं। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। सर्वेषां